मत्वा साम्बं शिवं ब्रह्म नागेशः कुरुते सुधीः बालानां सुखबोधाय परिभाषयन्तु शेखरं का परिपाठनीया तत् पाठितं किञ्चित् इदानीं तत्र अस्याः परिभाषायाः ज्ञापकं संज्ञाविधौ प्रत्ययग्रहणे न तदन्तग्रहणम् इति परिभाषा अस्याः परिभाषायाः ज्ञापकम् इति किञ्चित् पठितं किं सुप्तिङन्तं पदम् इति सूत्रे अन्तग्रहणमेव अस्याः ज्ञापकम् इति पठितं तावत्पर्यन्तं तदूर्ध्वं पठ भवतु इदानीं किम् उक्तम् एवं संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति एका परिभाषा अस्ति इति कथं वा वैयाकरणछात्राः जानन्ति इति प्रश्नः कृतः इत्युक्ते एतावत्पर्यन्तं मां पश्य एतावत्पर्यन्तं प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम् इति एका एव परिभाषा अस्ति इयं परिभाषा नास्ति सा परिभाषा किं प्रतिपादयति व्याकरणशास्त्रे यत्र यत्र प्रत्ययः श्रूयते तत्र सर्वत्रापि प्रत्ययान्तः इत्यर्थः स्वीकर्तव्यः इति प्रत्ययान्तः इति मया संक्षेपेण उच्यते वस्तुतः तत् प्रत्ययप्रकृत्यादिक तत् प्रत्ययान्तम् इत्यर्थः स्वीकर्तव्यः एवं किल इदानीम् अस्ति तर्हि सुप्तिङन्तं पदम् इति सूत्रे अन्त इति उच्चारणं मास्तु सुप्तिङौ पदम् इत्येव अस्तु एवम् उक्तेपि सुप्तिङौ इति प्रत्ययनिर्देशः विद्यते एवं च सुप्तिङौ सुप्तिङ् इति उभयोः पदम् इति संज्ञा भवति इत्युक्ते किं तात्पर्यं तस्य इत्युक्ते सुबन्तं तिङन्तं इति तयोः पदम् इति संज्ञा भवति तत् कथं सिद्ध्यति प्रत्ययग्रहणपरिभाषया सिद्ध्यति एवञ्च पाणिनिः किम् उच्चारयति सुप्तिङन्तं पदम् इति उच्चारयति शिष्यः किं पृच्छति भोः आचार्य सुप्तिङौ पदम् इत्युक्ते एव अलं तदानीम् अपि सुप्तिङन्तं पदम् इत्यर्थः लभ्यते किमर्थं वृथा प्रयासः क्रियते भवता इति प्रश्नः आचार्यः किमपि न वदति तर्हि शिष्यः चिन्तयति पृष्टे अहं बहुवारं पृष्टवान् तथापि आचार्यः किमपि न वदति इत्युक्ते किमपि ज्ञापयति किं ज्ञापयति इति शिष्यः प्राचीनग्रन्थान् सर्वान् पठति प्राचीनपरिभाषादिकं पठति तत्र एका परिभाषा उपलब्धा संज्ञाविधौ प्रत्ययग्रहणे न तदन्तग्रहणं कः अर्थः यत्र यत्र प्रत्ययः निर्दिश्यते तत्र सर्वत्र प्रत्ययान्तः इत्यर्थः स्वीकर्तव्यः सत्यं परन्तु सः विधिः यदि संज्ञाविधिः तर्हि प्रत्ययग्रहणे कृतेपि तदन्तस्य ग्रहणं न कर्तव्यम् इत्यस्ति तत् पठितवान् ओ तर्हि मया यथा प्रार्थितं मया इत्युक्ते शिष्येन आचार्यनिकटे किं प्रार्थितं सुप्तिङौ पदम् इत्येव अस्तु इति किल प्रार्थितं तत्तावत् संज्ञाविधिः यदि आचार्यः अन्तग्रहणं न करोति तर्हि तया परिभाषया ज्ञापितया संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषया तदन्तग्रहणम् इति न सम्भवति तर्हि किं भवति केवल सुप् इत्यस्य केवल तिङ् इत्यस्य पदसंज्ञा भवति तत्तावत् आचार्यस्य न इष्टं सुबन्तस्य तिङन्तस्य पदसंज्ञा इष्टा तर्हि अयम् अर्थः कदा सिद्ध्यति प्रत्ययग्रहणपरिभाषया न सिद्ध्यति यतः तां परिभाषां निवारयति इयं परिभाषा मम तावत् अयमर्थः इष्टः सुबन्तस्य तिङन्तस्य इति अतः अहं किं करोमि स्वतः एव मम
मुखतः एव उच्चारयामि, कण्ठतः वदामि। एवञ्च अन्तग्रहणमेव अस्याः ज्ञापकम् इति उक्तं। तत् तस्मिन्नेव दिने पाठितम्। इदानीं पुनः कश्चन किं पृच्छति, न पश्य, इदानीमपि पाणिनेः किञ्चित् वैयर्थ्यं विद्यते। पाणिनिक्रियायाः किञ्चित् पाणिनिकथनस्य वैयर्थ्यं विद्यते। अतः वदति संज्ञाकरणवेलायां सुपः तिङः एव पदसंज्ञा अस्तु, तत्र चिन्ता मास्तु। अन्यत्र कुत्रापि पदस्य इति पश्य, संज्ञा किमर्थं संज्ञा क्रियते इत्युक्ते विधिप्रदेशेषु व्यवहारार्थमेव संज्ञा विद्यते। तर्हि विधिसूत्रेषु अयं किं वदेत् पश्य, अत्र सुप् इत्यस्य तिङ् इत्यस्य च पदम् इति संज्ञां करोति। तदनन्तरं विधिसूत्रेषु पदस्य इति निर्दिशेत्, पदात् इति निर्दिशेत्। एवञ्च सुप्तिङौ पदम् इति कृत्वा केवल सुपः तिङः च पदसंज्ञा भवति। इदानीं तव क्लेशः इति उक्तं किल, कः क्लेशः? आचार्यस्य तावत् सुबन्तस्य एव पदसंज्ञा, तिङन्तस्य एव पदसंज्ञां तत् न सिद्ध्यति इति तव चिन्ता विद्यते किल। इयं चिन्ता मास्तु। विधिसूत्रेषु अत्र तावत् सुपः एव पदसंज्ञा, विधिसूत्रे पदस्य इति निर्दिष्टे तत्र सः तावत् संज्ञाविधिः नास्ति। अन्यः विधिः, आदेशविधिः, आगमविधिः, वर्णविधिः, कोऽपि विधिः भवति, संज्ञाविधिः नास्ति। तत्र अहं किम्, अत्र यद्यपि निवारणं करोति तथापि अहं किं तत्र किं कर्तुं शक्नोमि इत्युक्ते पदस्य इत्युक्ते सुबन्तस्य, पदस्य इत्युक्ते तिङन्तस्य, पदात् इत्यस्य सुबन्तात्, पदात् इत्यस्य तिङन्तात्। अवगच्छसि वा? एवञ्च तत्र सर्वत्र तव अत्र यद्यपि दोषः इव भाति, इदानीं कः विचारः? इदानीम् एतत् परिभाषा ज्ञापनाय पाणिनिः अन्तग्रहणं कृतवान् इति वदसि किल। अन्तग्रहणं विनापि अन्तग्रहणेन यः अर्थः सः अर्थः अन्तग्रहणं विनापि सिद्ध्यति। इत्युक्ते कथं? विधिसूत्रेषु पदम् इत्युक्ते पदशब्देन तिङ् एव गृह्यते, सुप् एव गृह्यते। तदनन्तरं तत्र परिभाषा आगच्छति। इयं संज्ञाविधौ परिभाषा तावत् अत्र एव निवारणं कर्तुं शक्नोति, विधिसूत्रेषु निवारणं कर्तुं न शक्नोति। अतः तत्र विधिसूत्रेषु सा परिभाषा आगच्छति। पदस्य इत्युक्ते सुबन्तस्य, तिङन्तस्य इत्यर्थः भवति। एवञ्च तव इष्टं पूर्णं भवति। तव किम् इष्टं? पदम् इति यत्र निर्दिश्यते तत्र सुबन्तं ग्राह्यं, तिङन्तं ग्राह्यं, तत्तावत् गृह्यते। एवञ्च अत्र अन्तग्रहणं पुनरपि व्यर्थम्। अवगच्छसि वा? तदानीं वदति न त्वया तावत् बहु ज्ञेयं विद्यते, बहवः विषयाः त्वया ज्ञेयाः। पदम् इति संज्ञा विद्यते किल, इयं संज्ञा द्विविधा विद्यते। द्विविधा इत्युक्ते सुप्तिङन्तं पदम् इत्यादि आचार्यस्य पाणिनेः पदम् इति कस्य संज्ञा भवेत् इति इच्छा विद्यते। किम् इच्छति पाणिनिः इत्युक्ते कुत्रचित् सुबन्तं विद्यते किल, तिङन्तं विद्यते किल, तयोः पदसंज्ञा भवतु इति कुत्रचित् इच्छति पाणिनिः। कुत्र? रामः पदसंज्ञा कस्य भवतु इति अस्य इच्छा विद्यते। रामः इति राम विसर्गः इति मिलित्वा तयोः पदसंज्ञा। गच्छति इत्यत्र गम् तिप् इति मिलित्वा पदसंज्ञाम् इच्छति। एवं कुत्रचित् किम् इच्छति इत्युक्ते प्रातिपदिकं विद्यते किल, पूर्वभागः, प्रकृतिभागः, केवलं तस्य पदसंज्ञाम् इच्छति पाणिनिः। प्रत्ययं विहाय केवल प्रकृतिभागस्य प्रातिपदिकस्य पदमिति संज्ञाम् इच्छति। कुत्र? स्वादिषु असर्वनामस्थाने इति सूत्रम्। स्वादिषु असर्वनामस्थाने
पश्य चतुर्थाध्याय पश्य मां पश्य चतुर्थाध्याये द्वितीयं सूत्रं विद्यते सौजसमौट् इति विद्यते तत्र सु औजस् अम् औटशस् इति एकविंशतिः प्रत्ययाः विहिताः एकः विषयः तदनन्तरं स्त्रीप्रत्ययाः विहिताः के प्रत्ययाः स्त्रीप्रत्ययाः तदनन्तरं तद्धितप्रत्ययाः विहिताः कुत्र एते सन्ति इत्युक्ते चतुर्थाध्यायस्य प्रथमपादादारभ्य पञ्चमाध्यायपरिसमाप्तिपर्यन्तम् एते सर्वेपि सन्ति मिलित्वा एतेषां सर्वेषां स्वादिप्रत्ययाः इति नाम किं नाम स्वादिप्रत्ययाः इत्युक्ते सु इत्यतः आरभ्य पञ्चमाध्यायपरिसमाप्तिपर्यन्तं प्रत्ययाः अत्र आदिः प्रत्ययः सु इति अन्त्यः प्रत्ययः कप् इति किं पाठितं वा कदापि मया स्वादिषु कप् प्रत्ययावधिषु इति निर्दिशति एवञ्च सुप्रत्ययादारभ्य कप् प्रत्ययपर्यन्तम् एका गोष्ठी एतेषां निर्देशं कथं करोति स्वादिः निर्देशं कथं करोति स्वादिः स्वादयः इति निर्दिशति एतेषु स्वादिषु प्रत्ययेषु त्रयः विभागाः अस्माभिः मुख्यतया ज्ञेयाः प्रथमविभागः तावत् सु औजस् इति एकविंशतिः प्रत्ययाः तदनन्तरं स्त्रीप्रत्ययाः तदनन्तरं तद्धितप्रत्ययाः इति विभागं कुर्मः सामान्यतया अवगतं वा एवञ्च स्वादयः इति एते स्वीक्रियन्ते एतान् प्रत्ययान् पाणिनिः पुनः द्वाभ्यां प्रकाराभ्यां पश्यति किम् इत्युक्ते एतेषां प्रत्ययानां मध्ये केषुचित् प्रत्ययेषु परेषु परत्र विद्यमानेषु पूर्वत्र विद्यमानस्य प्रातिपदिकस्य कस्य प्रातिपदिकस्य पदम् इति संज्ञा भवति कदाचित् तावत् भम् इति संज्ञा भवति इति संज्ञाद्वयम् एवञ्च एते सर्वे प्रत्ययाः एतेषु केषुचित् परेषु पूर्वस्य भसंज्ञा केषुचित् परेषु पूर्वस्य पदसंज्ञा केते प्रत्ययाः इत्युक्ते स्वा यचिभं तत् स्वीकुरु परत्र विद्यमानाः एते स्वादयः प्रत्ययाः यकारादयः भवेयुः कथं भवेयुः यकारः आदौ स्यात् अथवा अजादयः अच् यकारादयः अथवा यदि अजादयः स्युः तदानीं पूर्वस्य भम् इति संज्ञा अवगतं यदि एतदुभयं नास्ति तर्हि पूर्वस्य पदम् इति संज्ञा परत्र विद्यमानप्रत्ययाः यकारादयः अपि न सन्ति अजादयः अपि न सन्ति तदानीं पूर्वस्य का संज्ञा भवति पदसंज्ञा भवति अवगतं वा अन्यः विषयः परन्तु एतदुभयमपि पदसंज्ञा वा भवतु भसंज्ञा वा भवतु एतदुभयमपि सर्वनामस्थानं वद इति केषांचित् प्रत्ययानां नाम तेषु प्रत्ययेषु परेषु पूर्वस्य पदसंज्ञा अपि न भवति भसंज्ञा अपि न भवति स्वादयः इति प्रत्ययाः तेषां मध्ये सर्वनामस्थानम् इति केषांचित् नाम सर्वनामस्थानम् इति केषांचित् नाम केषां नाम इत्युक्ते पुल्लिङ्गशब्दविषये स्त्री सत्यं पुल्लिङ्गशब्दविषये स्त्रीलिङ्गशब्दविषये च सु औ जस् अम् औट् इति पञ्चानां सर्वनामस्थानम् इति नाम संज्ञा नपुंसकलिङ्गशब्दविषये तावत् जस् शस् किं जस् शस् इति उभयोः सर्वनामस्थानम् इति नाम सर्वनामस्थानम् इति किञ्चित् स्थानम् इति न स्वीकर्तव्यं संज्ञा सर्वनामस्थानम् इति संज्ञा पश्य एवञ्च मिलित्वा इति पश्यामः सप्त सन्ति
सु औजस् अम् औट् शी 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 इति आदेशः जश्शसो शिः जस् शस् जश्शसो शिः शी द्वयम् इति स्वीकुरु मिलित्वा इति पश्यामः सप्त सन्ति सर्वनामस्थानानि एतेषु सप्तसु परेषु पूर्वस्य कापि संज्ञा नास्ति एतद् भिन्नप्रत्ययेषु यकारादिषु अजादिषु परेषु पूर्वस्य भसंज्ञा तद् भिन्नेषु परेषु पूर्वस्य पदसंज्ञा अवगतं वा तर्हि पश्य पाणिनिशास्त्रे पदसंज्ञाद्वयमस्ति इत्युक्ते प्रकृतेः अपि पदसंज्ञा अस्ति प्रत्यय इदानीं किं केनचित् कः प्रश्नः कृतः सुप्तिङौ पदम् इत्येव अस्तु इति प्रश्नः कृतः तर्हि तत्पक्षे केवलप्रत्यययोः पदसंज्ञा सुप्तिङौ पदम् इति कृत्वा चिन्ता किं क्रियते कृत्वा विचिन्त्यते सुप्तिङ् इति उभयोः केवलप्रत्यययोः पदमिति संज्ञा केषुचित् प्रत्ययेषु परेषु प्रातिपदिकस्य पदमिति संज्ञा तर्हि पदसंज्ञाद्वयं विद्यते वा आं वा तथैव तिष्ठ इदानीं मया मूलभूताः अंशाः मया उक्ताः इतः परमेव विचारः इदानीं त्वया किं पृष्टं सुप्तिङौ पदम् इत्येव अस्तु अन्तग्रहणेन फलं किमपि नास्ति नूतनतया किमपि न साधयति इत्युक्ते तव किम् इष्टं पाणिनेः किम् इष्टं सुबन्तस्य पदसंज्ञा इष्टा तिङन्तस्य पदसंज्ञा इष्टा तदर्थमेव सुप्तिङन्तं पदमिति अन्तग्रहणं कृतवान् इति वदति किल पाणिनिः पाणिनिं प्रति शिष्यः वदति एतद् असाधु अहं प्रकारान्तरेण साधयामि सुप्तिङौ पदम् इत्येव पठ विधिसूत्रेषु पदस्य पदात् इति स्वीकुरुषे तत्र पदस्य इत्यस्य सुबन्तस्य पदान्तस्य पदस्य इत्यस्य कः अर्थः पदान्तस्य यतः पदशब्देन सुप् गृह्यते पदशब्देन तिङ् गृह्यते एवञ्च पदस्य इत्यस्य सुबन्तस्य इत्यर्थः पदस्य इत्यस्य तिङन्तस्य इत्यर्थः फलं समानमेव भवति कार्यं कस्य भवति सुबन्तस्य भवति अथवा तिङन्तस्य भवति तिङन्तविषये भवति एवं कुरु इति त्वया उक्तं किल सत्यं तर्हि त्वया इदानीं किं साधितं विधिसूत्रेषु पदस्य इति विधिसूत्रेषु प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदंशस्य ग्रहणम् इति परिभाषायाः सञ्चारं कृतवान् किल तदेव असाधु इति वदति किम् इत्युक्ते प्रत्ययग्रहणपरिभाषायाः नियमः विद्यते सा परिभाषा कुत्र प्रवर्तते इत्युक्ते यः प्रत्ययः किं यः प्रत्ययः यः शब्दः प्रत्ययमात्रविषयकः अस्ति यः शब्दः केवलप्रत्ययमेव बोधयति तादृशस्थलेषु एव सा परिभाषा प्रवर्तते यः शब्दः प्रत्ययमपि निर्दिश्यति प्रत्ययभिन्नमपि निर्दिश्यति तादृशशब्दानां विषये न प्रवर्तते प्रत्ययसामान्यनिर्देशः वद प्रत्यय अप्रत्यय उभयसामान्यनिर्देशः रामानुज इत्युक्ते रामानुजस्य निर्देशः गौरव इत्युक्ते विशेषेण गौरवस्य निर्देशः छात्र इत्युक्ते उभयोः न केवलम् उभयोः गच्छति किल कश्चन तस्यापि निर्देशः एवञ्च छात्रशब्दनिर्देशः न केवलं वैयाकरणनिर्देशः वैयाकरण अवैयाकरण उभयसामान्यभूतः निर्देशः प्रत्ययग्रहणपरिभाषा कुत्र प्रवर्तते इति शङ्कायां जातायां तत्र निर्णयः कृतः यः शब्दः केवल प्रत्ययपरः एव अस्ति तत्र एव सा परिभाषा प्रवर्तते इति अवगतं वा इदानीं त्वया एतत् तव स्मारितम् अहं स्मारितवान् इदानीं त्वया किं पृष्टं
सुप्तिङौ पदम् इति अस्तु इति उक्तवान् तर्हि पदसंज्ञा केवल सुप् प्रत्ययस्य केवल तिङ् प्रत्ययस्य शब्दः अस्ति पदमिति संज्ञा अस्ति विधिसूत्रेषु पदस्य इत्युक्ते पदस्य इत्यस्य पदप्रकृत्यादिकपदान्तस्य पदस्य इत्युक्ते पदान्तस्य इत्युक्ते सुबन्तस्य इत्यर्थः इति उक्तवान् किल कया कस्याः परिभाषायाः सञ्चारेण त्वया एवं कृतं प्रत्ययग्रहणपरिभाषा तत्र न प्रवर्तते किं कारणं पदम् इति न केवलम् अनयोः प्रत्यययोः संज्ञा पदमिति प्रकृतेः अपि संज्ञा एतावता उक्तं मया तर्हि यः शब्दः यः निर्देशः प्रत्यय अप्रत्यय उभय सामान्यः तत्र इयं परिभाषा न प्रवर्तते तर्हि अरसरनम्बि पुरुषन कैवुट्टान इति द्रविडभाषायाम् एका सूक्तिः राजा तावत् मां पालयिष्यति इति विचिन्त्य भर्तारं त्यक्तवती काचन स्त्री तदनन्तरं स्वगृहात् बहिर्निष्क्रान्ता राजा अपि त्यक्तवान् भर्ता अपि त्यक्तवान् तद्वत् सुप्तिङन्तं पदम् इत्यत्र अन्तग्रहणं मास्तु एतद् व्यर्थं तत्र तावत् अन्तशब्दार्थं साधयामि अन्तशब्दं साधयामि अन्तशब्दार्थं तम् अर्थम् आनयामि इति उक्तवान् किल तत्र सा परिभाषा न उपकुरुते एतद् विचिन्त्य एव पाणिनिः किं कृतवान् एवं मास्तु अहम् अत्रैव अन्तग्रहणं करोमि इति अत्र कृतवान् पुनः एकवारं पठ पङ्क्तिः तावत् एका एव पङ्क्तिः विद्यते इदानीं 20 निमेषाः गताः पङ्क्तिः एका एव प्रत्यययोः सुप्तिं प्रत्यययोः पदसंज्ञायां सत्यामपि प्रत्ययग्रहणपरिभाषया इत्युक्ते अन्यत्र यत्र पदम् इति शब्दं गृह्णाति तत्र तस्याः परिभाषायाः सञ्चारेण प्रत्ययग्रहणपरिभाषया तदन्तग्रहणसम्भवात् एवं ज्ञापनं कृतम् अन्तग्रहणेन संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति ज्ञापयति फलं नास्ति इति अयं वदति फलं नास्ति किल किं फलं नास्ति इत्युक्ते अन्तशब्दः एव मास्तु त्वया इतः पूर्वं कीदृशविचारः क्रियते इत्युक्ते व्यर्थं सत् ज्ञापयति अन्तशब्दः एव मास्तु अन्तशब्दं विनापि प्रथमं त्वं न आगतवान् इदं ज्ञापकम् इति यत्र उच्यते तत्र सर्वत्र सः शब्दः व्यर्थः इति तात्पर्यं किम् उक्तवान् सुप्तिङौ पदम् इत्येव अस्तु सुप्तिङौ पदम् इति उक्ते एव प्रत्ययग्रहणपरिभाषा अत्र प्रवर्तते वस्तुतः सुप्तिङन्तं प्रत्ययग्रहणपरिभाषा अत्र प्रवर्तते एव विधिसूत्रेषु एव न प्रवर्तते इदानीं तावत् सुप् इत्येव निर्दिश्यते तिङ् इत्येव निर्दिश्यते भेदः विद्यते वा इतः पूर्वं यः विचारः तदानीं तावत् पदशब्देन पदान्तस्य ग्रहणं तदानीमेव क्लेशः यतः पदम् इति संज्ञा तावत् उभयसाधारण विद्यते सुप्तिङौ पदम् इति पक्षे तावत् सुप् तिङ् इति तावत् विशेषनिर्देशः सुप् तिङ् इति सुप् शब्दः केवलप्रत्ययपरः केवलप्रत्ययरूपः तिङ् इति शब्दः केवलप्रत्ययरूपः प्रत्यय अप्रत्यय उभयसामान्यः उभयसामान्यनिर्देशः नास्ति अतः अत्र परिभाषा प्रवर्तते एव सुप्तिङौ पदम् इत्युक्ते अपि सुप्तिङन्तौ पदम् इति सिद्ध्यति सुप्तिङौ पदम् इत्युक्ते सुप्तिङन्तौ पदम् अवगतं वा इति सिद्ध्यति तर्हि किमर्थम् अयं वृथा किं प्रयत्नं करोति अयं यथा वा अयम् अध्यापकः वृथा पाठयति अयं श्वः तावत् कुत्रापि गमिष्यति किमर्थं व्यर्थं पाठयति अयं तद्वत् किमर्थं पाणिनिः व्यर्थं कण्ठशोषं कुरुते कण्ठं शोषयति अयं सुप्तिङन्तम् इति अन्तशब्दः मास्तु अन्तशब्दः व्यर्थः परन्तु व्यर्थमपि यतः प्रयुक्तवान् तेन किं ज्ञापयति येनां परिभाषां ज्ञापयति अतः यदि अन्तग्रहणं न करोमि अहं प्रतिग्रहणपरिभाषया एव अन्तशब्दस्य अन्तार्थः सिद्ध्येत् इति यदि अहं न पठामि तर्हि संज्ञाविधौ प्रत्यग्रहणे इति परिभाषया अन्तग्रहणस्य प्रतिग्रहणपरिभाषायाः निषेधः भवति एवञ्च अन्तग्रहणमेव अत्र न प्राप्नोति परन्तु मम इष्टम् इति कृत्वा
पठितम् इति उक्तं तदनन्तरं पुनः किं पृच्छति एतदेव मास्तु अतः संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति तथैव अस्तु अत्र सुप्तिङ्गौ पदम् इत्येव अस्तु तदनन्तरम् अन्यत्र अहं कार्यं करोमि अवगच्छति वा अन्यत्र अहं सर्वं करोमि एवञ्च इदानीमपि अन्तग्रहणेन फलं नास्ति अन्तग्रहणे फलं नास्ति इत्युक्ते इदं तात्पर्यम् अन्तग्रहणेन यः अर्थः साध्यते सः अर्थः तावत् अन्ते मया साध्यते अतः इदानीम् अन्तशब्देन अस्याः परिभाषायाः ज्ञापनमेव न भवतु अन्यत्र कुत्रापि इयं परिभाषा नावश्यकी इति न वदति अस्याः परिभाषायाः इदं मास्तु इति अदानीं भवति न त्वदुक्तरीतिः तावत् असाधुः विद्यते अथवा असाध्वी विद्यते किं कारणम् इत्युक्ते तत्र पदम् इति तावत् प्रत्यय अप्रत्यय उभयसामान्यं विद्यते पदशब्दः तथा विद्यते अतः तत्र प्रत्ययग्रहण परिभाषा न प्रवर्तते அரசன் நம்பி புருஷனை கைவிட்டா மாதிரி ஆயிடும் पठ तदेव पुनः एकवारं पठित्वा समापय पदसंज्ञा स्वादि विषये प्रकृतिनिष्ठा अतः निष्ठतया पदग्रहणं प्रत्ययमात्रग्रह न पदग्रहणे प्रत्ययमात्रग्रहणत्वं नास्ति तदेव किल पदग्रहणं केवल प्रत्ययग्रहणरूपं नास्ति प्रत्यय अप्रत्यय उभयसामान्यग्रहणे तावत् परिभाषा न प्रवर्तते टेक्निकल एरर् इति वदन्ति किल तदनन्तरं कुत्र अस्याः परिभाषायाः अर्थाधिकम् इति द्रष्टव्यं तर्हि सुप्तिङन्तं पदम् इति सूत्रं पठ न केवलं सूत्रं तद् भाष्यं पठ एतत् सर्वम् अवगच्छसि तदनन्तरम् उपरि अवतप्ते नकुलस्थितम् इदानीं प्रत्ययग्रहणपरिभाषा विद्यते किल तत्र मुख्यतया अंशद्वयं बोधितं वस्तुतः यः शब्दः उच्चार्यते स एव शब्दः अस्माभिः स्वीक्रियते उच्चारितमेव शब्दं स्वीकुर्मः उच्चारितभिन्नं शब्दं कदापि न स्वीकुर्मः एवम् अस्माकं मनुष्यसामान्यस्य अयमेव स्वभावः किमर्थम् एवं न करोषि इति पृष्टे किं वदति सर् भवता न उक्तं सर् इति किल वदेत् किमर्थं यद् उक्तं तदेव कुरुषे वा सर् एवमेव कर्तुं शक्यते सर् यद् अनुक्तं तत् कथं वा ज्ञातुं पारयामि इति सः वदेत् एवञ्च यद् उच्यते तदेव स्वीक्रियते इति सर्वेषामपि स्वभावः विद्यते परन्तु प्रत्ययग्रहणपरिभाषायां किं कृतम् अंशद्वयं बोधितं प्रत्ययविषये एवं मास्तु यः प्रत्ययः निर्दिष्टः स एव ग्राह्यः इति न तदन्तः शब्दः ग्राह्यः इत्युक्ते यं प्रत्ययं निर्दिशति सः प्रत्ययः यस्मिन् शब्दसमुदाये अन्त्यः भवेत् तादृशशब्दसमुदायं स्वीकुरु एवञ्च अन्ते कश्चन नियमः कल्पितः न केवलम् एवम् आदौ तस्य समुदायस्य आदौ कः स्यात् इत्युक्ते अयं प्रत्ययः यस्मात् प्रकृतिभागात् विहितः सः प्रकृतिभागः आदौ स्यात् उभयत्र लाक् कृतं वस्तुतः एकः प्रत्ययः निर्दिश्यते उच्चार्यते यः प्रत्ययः उच्चार्यते स एव ग्राह्यः इति लोके नियमः विद्यते अत्र तावत् तदन्तः ग्राह्यः इति
अन्ते नियमः कृतः न केवलम् अन्ते आदौ अपि नियमः कृतः आदौ अयमेव शब्दः स्यात् कः अयं प्रत्ययः यस्मात् विहितः विधानकाले पाणिनिः यदा वा तं प्रत्ययं विधत्ते तदानीं पूर्व अवधित्वेन यं शब्दं निर्दिश्य विधानं करोति स एव शब्दः आदौ स्यात् उभयत्र लाक् कृतम् अवगतं वा एतदेव अंशद्वयम् इति उच्यते तर्हि पश्य कुत्रापि सूत्रे इक्त पश्य इक्त इति पाणिनिः निर्दिशति इक्त इति प्रत्ययः एवं यदि निर्दिशति तर्हि अस्माभिः कीदृश अर्थः स्वीकर्तव्यः वद किमर्थं त्वं वद सः गमिष्यति सः तस्य विश्वासं मा कुरु प्रायः BA परिसमाप्य MA मध्ये सः अन्यत् अपि पठेत् अन्यत् शास्त्रमपि पठेत् सः त्वया एव पठितव्यं MA सर्वं वद इक्त इति निर्दिशति तर्हि कीदृश अर्थः स्वीकर्तव्यः इक्त इति प्रत्ययः शीघ्रं वद इक्तप्रकृत्यादिक इक्तप्रत्ययान्त इति एवम् उक्तं किल इत्युक्ते इक्त इति वदति पाणिनिः कुत्रापि सूत्रे इक्त इत्यस्य इक्त इत्येव अर्थः न स्वीकर्तव्यः अयम् इक्तप्रत्ययः यस्मात् प्रातिपदिकात् विहितः तत् प्रातिपदिकम् आदौ स्यात् अयम् इक्तप्रत्ययः अन्ते स्यात् एवम् अर्थः अस्माभिः स्वीकर्तव्यः एतत् सर्वं चिह्नं विद्यते तव नायिका एवं करोति तर्हि किं करोषि ओ एवम् इत्युक्ते तडागसमीपं गन्तव्यम् एवम् इत्युक्ते नदीसमीपम् इति जानासि किल एवमेव अत्रापि चिह्नं सः इक्त इति वदेत् तर्हि इक्तेन किं वदति इक्तेन तर्हि इक्तप्रकृत्यादिक इक्तप्रत्ययान्तेन वद सुपी इति वदति तर्हि कः अर्थः सुबन्ते वद तिङः इति वदति कः अर्थः तिङन्तात् अथवा तिङन्तस्य अवगतं वा एवम् अर्थः स्वीकर्तव्यः तर्हि इदानीं किञ्चित् क्षेपे इति एकं सूत्रं क्षेपे कः अर्थः सप्तम्यन्तम् एकं पदं सप्तम्यन्तम् एकं पदं सप्तम्यन्तं पदं समासप्रकरणं तत् किं प्रकरणं समासप्रकरणं सप्तम्यन्तस्य पदस्य मां पश्य इक्त इति प्रत्ययेन साकं समासः भवति पाणिनिः केवलम् एवमेव वदति सप्तम्यन्तस्य पदस्य इक्त इत्यनेन समासः भवति तर्हि इक्त इति उक्तवान् वा अस्माभिः कः अर्थः स्वीकर्तव्यः इक्तप्रकृत्यादिक इक्तप्रत्ययान्तेन समासः अवगतम् इदानीं इदानीम् अस्माकं किञ्चित् कश्चन समासः इष्टः अवतप्ते नकुलस्थितं किम् अवतप्ते नकुलस्थितं तवैतत् इति अयम् अभिप्रायः प्रथम पदस्य अर्थं वदामि स्थितं नाम स्थितिः तिष्ठति किल तस्य स्थितिः इति नाम स्थितं नाम स्थितिः नकुलः इति कश्चन जन्तुः प्राणी नकुलस्य स्थितं नकुलस्थितं किं नकुलस्य स्थितं नकुलस्थितं नकुलस्य स्थितिः इत्यर्थः कुत्र नकुलः तिष्ठति इत्युक्ते मृत् तावत् अवतप्ता विद्यते उष्णम् अधिकं विद्यते नकुलस्य अयं स्वभावः कुत्रापि क्षणं न तिष्ठति इतस्ततः भ्रमण्येव अस्ति सः
तर्हि तादृशनकुलः यदि अत्युष्णस्थले तिष्ठेत् किं तूष्णीं तिष्ठेत् सः इतस्ततः गच्छन्नेव किल भवेत्। एवञ्च अवतप्तम् इत्युक्ते अत्युष्णस्थाने नकुलस्य स्थितिः यथा भवति तथा गौरवस्य स्थितिः भवति। कदापि एकस्मिन् स्थाने न तिष्ठति, एवं गच्छति एवं करोति सः। तव स्थितं नकुलस्य स्थितं कथमस्ति, गौरवस्य स्थितं कथमस्ति, अवतप्ते नकुलस्थितं तवैतत्। किमर्थम् एवं करोति, आगत्य सर्वं गन्तव्यं सर अत्र गन्तव्यं सर इति एवं ब्रवीति। किम् एतत्, अवतप्ते नकुलस्थितमेव भाति तव एतत् अवतप्ते नकुलस्थितम्। अत्र किं जातम्, अवतप्ते इति इदानीम् इतः परं विषयं शृणु। अवतप्ते इति सप्तम्यन्तं पदं, नकुलस्थितम् इति तावत् समासः। पूर्वम् एकः समासः, नकुलस्य स्थितं नकुलस्थितं वद, नकुलस्थितम्, इदानीं सः समासः। अवतप्ते इति शब्दस्य नकुलस्थितम् इति शब्देन पुनः समासः। अवतप्ते नकुलस्थितम् अवतप्ते नकुलस्थितम् इति अलुक्समासः। किम्, अवतप्ते नकुलस्थितम् इत्युक्ते अयम् अभिप्रायः। तव एतत् कर्म, इदानीं त्वं किम्, इदानीं भवान् किं करोति तत् कथमस्ति, अवतप्ते नकुलस्थितमस्ति तव इति निन्दति, क्षेपे विद्यते। क्षेपरूपे अर्थे समासः भवति। अवतप्ते नकुलस्थितं जातं। क्षेपे तु सूत्रस्य अयमर्थः सप्तम्यन्तं पदं, तस्य तावत् क्षेपे रूपे अर्थे इक्तप्रत्ययान्तेन क्तान्तेन सह समासः भवति, सर्वं जातम्। इदानीं प्रश्नः, पुनः एकवारं वद, कथं समासः कस्य भवति, सप्तम्यन्तस्य भवति। अवतप्ते सप्तम्यन्तं वा, आम् भवतु। केन सह समासः भवति, इक्तेन इति उक्तवान्। इक्त इति अयं कः, प्रत्ययः। तर्हि तत्र किं कर्तव्यं, प्रत्ययप्रकृत्यादिकप्रत्ययान्तं पदं ग्राह्यम्। इक्त इति कस्मात् विहितः, स्था इति धातोः परत्र विद्यतः। नकुलस्थितमिति नकुलशब्दात् न विहितः। नकुलप्रातिपदिकात् स्थित इति स्थितशब्दः यदा निष्पद्यते तदानीं स्थाधातोः परत्र एव इक्तप्रत्ययः आगतः, नकुलशब्दात् परत्र नागतः। तर्हि इक्त इत्युक्ते इक्तप्रकृत्यादिक इक्तप्रत्ययान्तेन इत्यर्थः स्वीकर्तव्यः। इक्तप्रकृत्यादि इक्तप्रत्ययान्तं किं तत् इत्युक्ते स्थितमित्येव। नकुलस्थितशब्दः तथा नास्ति। तर्हि नकुलशब्दं त्यक्त्वा केवलस्थितशब्देन समासः कर्तुं शक्यते। एतत् परिभाषारीत्या, प्रत्ययग्रहणपरिभाषारीत्या केवलस्थितशब्देन समासः, अवतप्ते स्थितम् इति यदि वदसि तद् अहम् अङ्गीकरोमि। अवतप्ते स्थितम् इति, अवतप्ते नकुलस्थितम् इति शब्दे तावत् आदौ अन्यः कश्चन विद्यते, तेन सह समासः न कर्तुं शक्यते। तर्हि त्वया कथं कृतः इति आक्षेपः। परन्तु अस्माकम् इदं रूपम् आवश्यकम्। अतः एका परिभाषा अस्माभिः वैयाकरणैः स्वीक्रियते, कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम्। नियमः तावत् नियमस्य किञ्चित् शैथिल्यं भवति। सत्यं प्रत्ययाः बहुविधाः सन्ति। तद्धितप्रत्ययाः, कृत्प्रत्ययाः, तिङ्प्रत्ययाः, सनादयः प्रत्ययाः, विकरणप्रत्ययाः बहुविधाः सन्ति। तेषां प्रत्ययानां मध्ये कृत्प्रत्ययाः सन्ति किल। कृत्प्रत्ययानां विषये कश्चन विशेषः विद्यते। यदा कृत्प्रत्ययः निर्दिश्यते तदा न केवलं प्रकृत्यादिककृदन्तं ग्राह्यम्, अपि तु आदौ यदि किञ्चित् कारकं विद्यते कारकमपि ग्रहीतुं शक्यते। गतिः इति काचन विद्यते, गतिः अपि ग्रहीतुं शक्यते। प्रादयः प्रापरा अपासं अनु इति सन्ति किल, तेषां गतिः इत्यपि नाम विद्यते। गतिश्च उपसर्गाः क्रियायोगे गतिश्च इति सूत्रम्। इदानीं पुनः वद, मां समापयामि। एवञ्च भोः छात्र, इतरप्रत्ययानां विषये यः प्रत्ययः निर्दिष्टः तत्प्रकृत्यादिकतत्प्रत्ययान्तः एव ग्राह्यः,
परन्तु कृत् प्रत्ययानां विषये न केवलं तत्प्रकृत्यादिक तत्प्रत्ययान्तः कारकपूर्वक कृत् प्रकृत्यादिक कृदन्तोपि ग्राह्यः गतिपूर्वक कृत् प्रकृत्यादिक कृदन्तोपि ग्राह्यः केवल कृत् प्रकृत्यादिक कृदन्तोपि ग्राह्यः कृत् ग्रहणे गति कारकपूर्वस्यापि ग्रहणम् तर्हि प्रकृते इक्तेन इति कृत् प्रत्ययः इक्त इति कः प्रत्ययः कृत् प्रत्ययः तस्य कृत् इति संज्ञा विद्यते एवञ्च इक्तेन इत्यस्य इक्तप्रकृत्यादिक इक्तप्रत्ययान्तेन गतिपूर्वक इक्तप्रकृत्यादिक इक्तप्रत्ययान्तेन कारकपूर्वक इक्तप्रकृत्यादिक इक्तप्रत्ययान्तेन त्रिभिः अपि सः समासः भवति इति त्रयः अर्थाः तर्हि नकुलस्थितं कथं विद्यते नकुलशब्दात् नकुलः इति तत्र कारकं विद्यते कर्तृकारकं विद्यते नकुलस्य स्थितम् इति नकुलकर्तृकं स्थितम् इत्यर्थः एवञ्च तत्र समासः भवतु नाम तत्र समाससाधनार्थम् इयं परिभाषा आवश्यकी तेन अवतप्ते नकुलस्थितम् इति गौरवविषये व्यवहारः सम्यक् चलति चिन्ता मास्तु अवगतं वा समापयामः श्रीगुरुभ्यो नमः